सम्भाषणसन्देशसंस्कृतमासपत्रिकायां प्रकाशितानां बालकथानां ध्वनिप्रसारणम् इदं बालमोदिनी इति। गोपीचन्दः सुप्रसिद्धः महाराजः। सः मातुः उपदेशानुसारं राज्यस्य त्यागं कृत्वा गोरखनाथस्य शिष्यः अभवत्। गुरुः गोरखनाथः प्रथमदिने एव शिष्यम् उद्दिश्य भिक्षायाचनं कृत्वा आगच्छतु इति आदिष्टवान्। गोपीचन्दः भिक्षायाचनार्थं जनानां समीपं गतवान्। जनाः तं महाराजमेव मत्वा तस्मै मुक्तहस्तेन नाणकानि आभूषणानि च दत्तवन्तः। तदा महाराजः चिन्तितवान्, अहं मातुः सकाशात् अपि कामपि भिक्षां प्राप्नोमि इति। अतः सः मातुः समीपं गतवान्। माता गोपीचन्दं, भोः, भवान् सावधानं शृणोतु। इदानीमहं काचित् गृहिणी अस्मि, भवान् च कश्चन योगी। अहं भवते यादृशीं भिक्षां ददामि चेदपि सः भवतः समीपे आजीवनं न तिष्ठति। अतः अहं भवते भिक्षारूपेण 3 वचनानि ददामि, तानि भवान् उपदेशरूपेण गृह्णातु, आजीवनम् अनुसरतु च इति उक्त्वा तानि वचनानि एवम् उक्तवती। भवान् सर्वदा सुरक्षिते दुर्गे एव तिष्ठतु, सर्वदा स्वादिष्टं भोजनम् एव करोतु, सुखमये सुगन्धिते तल्पे शयनं करोतु, एतानि एव 3 वचनानि इति। एतानि श्रुत्वा गोपीचन्दः निरतां विस्मितः अभवत्। सः उक्तवान्, अम्ब, अहं भवत्याः वचनानुसारमेव विरक्तः जातः। इदानीमहं महाराज नास्मि, परन्तु भवत्याः वचनानि तु महाराजमुद्दिश्य कथ्यमानानि इव सन्ति। किमेतत् इति माता उक्तवती। योगिन्, मम वचनानाम् अर्थः भवता न अवगतः। सुरक्षिते दुर्गे तिष्ठतु इति मया उक्तं। गुरुसन्निधिः इव अत्यन्तं सुरक्षितः दुर्गः, अतः तत्र तिष्ठतु इति प्रथमवचनस्य तात्पर्यम्। भोजनं कदा स्वादिष्टं भवति? यदा भवान् बुभुक्षितः भवति तदा एव खलु? अतः द्वितीयवचनस्य अर्थः अस्ति यदा बुभुक्षितः भवति तदा एव भोजनं करोति इति। सुखमये सुगन्धिते तल्पे शयनं करोतु इत्यस्य अर्थः अस्ति भवता अधिककालं जागरिते एव भवितव्यं। यत्र निद्रां बाधते तदा तत्रैव शयनं करोतु। तदा क्रियते चेत् तत् स्थानं कण्टकमयी भूमिः चेदपि सुखमयं सुगन्धितं तल्पं भवति इति। मातुः वचनानां वास्तविकम् अर्थं ज्ञात्वा गोपीचन्दः नितरां सन्तुष्टः अभवत्। सः तानि उपदेशवचनानि श्रद्धया पालितवान्।